सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सप्तमस्य दशकस्य पञ्चमः श्लोकः। यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दिव्यन्ति दिव्या जनास्तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्। पदच्छेदः। यस्मिन् नाम चतुर्भुजाः हरिमणिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशः राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदाः दिव्यन्ति दिव्याः जनाः तत् ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्। अन्वयः। यस्मिन्नाम चतुर्भुजाः हरिमणिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशः राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदाः दिव्याः जनाः दीव्यन्ति निरस्तसर्वशमलं वैकुण्ठरूपं ते तत् धाम जयेत्। वैकुण्ठे कीदृशाः जनाः निवसन्ति? जनाः किं कुर्वन्तः वैकुण्ठं प्राप्नुवन्ति इत्यतः आह। यस्मिन्नाम यादृशे पदे भगवतः वैकुण्ठाख्ये निलये वैकुण्ठलोके यस्मिन्नाम नाम प्रसिद्धे तु अर्थे वा यस्मिन्नाम जनाः दीव्यन्ति रमन्ते। कीदृशाः जनाः वैकुण्ठलोके रमन्ते? चतुर्भुजाः हरिमणिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशः राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदाः दिव्याः जनाः दिव्यन्ति। एकमेकं पठामः। चतुर्भुजाः चत्वारः भुजाः कराः येषां ते चतुर्बाहवः भगवत्सदृशाः चतुर्भुजाः जनाः वैकुण्ठे वसन्ति। शङ्खचक्र गदा पद्मधारिणः सारूप्यमुक्तिं प्राप्तवन्तः जनाः एते। मुक्तिः चतुर्धा सालोक्यं सामीप्यं सारूप्यं सायुज्यं। सालोक्यम् अर्थात् भगवतः लोके वसति। सामीप्यं भगवतः समीपे वसति। सारूप्यं भगवद्रूपमिव रूपं भवति। सायुज्यं भगवति लयं प्राप्नोति। चतुर्भुजाः जनाः वैकुण्ठे दीव्यन्ति। पुनः कीदृशाः? हरिमणिश्यामावदातत्विषः हरिमणयः इव श्यामा अवदाता च त्विट् येषां ते। हरिः इन्द्रः हरिमणि इन्द्रनीलरत्नं श्यामा कृष्णा अवदाता निर्मला स्वच्छा त्विट् त्विट् नाम शोभा प्रकाशः प्रभारुग् रुचिस्त्विड्भा भाश्छवि द्विति दीप्तयः इति अमरकोशे नामानि। नील निर्मलकान्तिः इत्यर्थः। इन्द्रनीलोपलानि इव स्वच्छ श्याम शोभावन्तः जनाः। वैकुण्ठवासिनः सर्वे नीलवर्णीयाः इत्यर्थः। पुनः नानाभूषणरत्नदीपितदिशः नानाभूषणानि तेषु खचितानि रत्नानि तैः मरतक माणिक्यादिभिः रत्नैः तैः दीपिताः प्रकाशिताः दिशः यैः ते। नानाविधेषु भूषणेषु आभरणेषु किरीट मकुटाङ्गदादिषु नानाविधाभरणेषु
खचितैः मरकतादिभिः रत्नैः शोभितदिशः मकुट मकरकुण्डल मञ्जीरादिषु भूषणेषु प्रत्युक्तानि रत्नानि तैः द्योतित दिगन्तरालाः एवं विधाः जनाः वैकुण्ठे दीव्यन्ति। पुनः कीदृशाः? राजद्विमानालयाः। राजन्तः विमानालयाः येषां ते राजद्विमानालयाः। विमानालयाः व्योमयानानि। विमानं व्योमयाने सार्वभौमगृहेऽपि च इति मेदिनीकारः। मणि किङ्किणी जालमालादिभिः शोभमान सार्वभौम गृहसहिताः जनाः। मणिकिङ्किणी जालमालादिभिः शोभितानि विमानानि आलयः गृहम् येषां ते तादृशाः सन्तः जनाः राजद्विमानालयाः। पुनः भक्तिप्राप्त तथाविधोन्नतपदाः। भक्त्या प्राप्तं तथाविधम् उन्नतं पदं यैः ते फलेच्छारहितया भगवति परमप्रेमरूपया भक्त्या लब्ध तादृशोन्नतस्थानाः। तु कथम् एते जनाः वैकुण्ठं प्राप्तवन्तः? भक्त्या एव। फलाभिसन्धिरहितया प्रेमलक्षणया भक्त्या प्राप्तं लब्धं तथाविधम् उन्नतं पदं स्थानं यैः ते तादृशाः सन्तः दिव्यन्ति। दिव्याः च ते दिव्याः च भगवत्स्वरूपाः शुद्धसत्त्वमयमूर्तयः जनाः भक्ताः वैकुण्ठलोके दिव्यन्ति रमन्ते द्योतन्ते। भगवत्सारूप्यं प्राप्ताः दिव्यन्ति। दिव् क्रीडा धातोः लट्लकारे परस्मैपदे प्रथमपुरुषबहुवचनं रूपम्। भगवत्सारूप्यस्य प्राप्तिः कर्मणा न भवति इति द्योतयति। भक्त्या एव भवति। अनेन वैकुण्ठे सर्वे जनाः भगवत्सारूप्यं प्राप्ताः एव वर्तन्ते इति सूचितम्। यत्र एवं तत्तादृशं ते तव निरस्तसर्वशमलं निरस्तानि पराकृतानि निराकृतानि सर्वाणि सकलानि शमलानि अज्ञानतत्कार्याणि यस्मात् तत् धाम। निरस्तसर्वशमलं धाम। शमलं नाम पुरीशं मालिन्यं मलं निराकृत सर्व अज्ञानतत्कार्यजातं वैकुण्ठरूपं वैकुण्ठाख्यं ते तव ईश्वरस्य विष्णोः तत् प्रसिद्धं धाम निलयः जयेत् सर्वोत्कर्षेण वर्तताम् सर्वोत्कृष्टतया प्रकाशताम्। जिजये इत्यस्मात् प्रार्थनायां लिङ्लकारे परस्मैपदे प्रथमपुरुष एकवचनं रूपम्। वैकुण्ठनिलयस्य एवंविध गुणगणसमग्रतया जयः प्रार्थ्यते इति भावः। भागवते द्वितीये स्कन्धे उच्यते यत्र वैकुण्ठे सुरासुरार्चिताः हरेः अनुव्रताः विहरन्ति ते कीदृशाः? श्यामावदाताः शतपत्रलोचनाः पिशङ्गवस्त्राः सुरुचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन्मणिप्रवेकनिष्काभरणाः सुवर्चसः प्रवालवैडूर्यमृणालवर्चसः परिस्फुरत्कुण्डलमौलिमालिनः इति। श्यामावदाताः नारायणीये अपि अस्माभिः दृष्टं हरिमणिश्यामावदातत्विषः इति। शतपत्रलोचनाः पद्मलोचनाः पिशङ्गवस्त्राः पीतवसनाः सुरुचः कान्तियुक्ताः सुपेशसः सुन्दराः सर्वे चतुर्बाहवः उन्मिषन्मणिप्रवेक प्रवेक नाम श्रेष्ठ निष्काभरणम् उरोभूषणमस्ति एवं निष्काभरणयुक्ताः
सुवर्चसः तेजोमयाः प्रवालवैडूर्य मृणालवर्चसः परिस्फुरत्कुण्डलमौलिमालिनः जनाः इति। पुनः श्लोकः अस्ति। भ्राजिष्णुभिर्यः परितो विराजते लसद्विमानावलिभिर्महात्मनाम्। भ्राजिष्णुभिः प्रकाशपूरितैः महात्मनां लसद्विमानावलिभिः यः वैकुण्ठलोकः परितः सर्वत्र विराजते इति। नारायणीये राजद्विमानालयाः इति पदमस्ति खलु, समानार्थः। अस्तु। यादृशे भगवतः निलये चतुर्बाहवः इन्द्रनीलोपलानि इव स्वच्छ श्यामशोभावन्तः किरीट मकुटाङ्गदादिषु नानाविधाभरणेषु खचितैः रत्नैः शोभितदिशः मणिकिङ्किणीजालमालाभिः शोभमानसार्वभौमगृहयुक्ताः च भगवत्स्वरूपाः जनाः रमन्ते यत्र सर्वमपि अज्ञानकार्यजातं निराकृतमस्ति वैकुण्ठाख्यं तत् भगवतः प्रसिद्धं धाम सर्वोत्कर्षेण वर्तताम् इति सारः। यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनास्तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।